ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायकृतिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भ्वादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे चतुर्विंशत्युत्तरशततमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ द्रुभये इति धातोः विषये पठितं। तत्र द्रुविदारणे इति क्रयादेः अयं मित्वार्थः अनुवादः भवति इति तत्र उक्तम्। ततश्च तृणन्तं प्रेरयति दरयति इति एकं रूपमपि तत्र णिजन्तं दृष्टं। भयात् भिन्नार्थे तु दारयति, नाम तत्र ह्रस्वः न भवति, तत्र दारयति इत्येव भवति इति दृष्टं। ततः धात्वन्तरम् एव इदं, नाम क्रयादिगणस्थः अयं धातुः न इति तेषां मते तु दरति दरतः दरन्ति इत्यादीनि रूपाणि अपि अत्र भवन्ति। तत्र माधवाचार्येण कृतं विश्लेषणमपि अत्र उक्तं यत् अतस्मृदृत्वर इत्यादि सूत्रे दृ इति दीर्घस्थाने ह्रस्वत्वेनापि एतं धातुं केचन पठन्ति इति। तत्तु न इति माधवाचार्यः कथयति। तदनन्तरं नृणये इति धातुः पठितः। अस्यापि अत्र क्रयादिषु पठितस्य अनुवादः एव। नयात् भिन्नार्थे तु नारयति इति रूपं भवति। तदनन्तरं शापाके इति धातुः पठितः। श्रयि इति अस्मिन्नेव भ्वादिगणे यः धातुः पठितः तस्य कृतात्वस्य शा इति अदादिगणे पठितस्य आकारान्तस्य च धातोः अत्र अनुकरणं कृतं वर्तते मित्वार्थं। तत्र उभयोः अपि धात्वोः अत्र मित्वार्थम् अनुकरणं कृतं वर्तते इति लुग्विकरणयोरलुग्विकरणस्य ग्रहणम् अपि च लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति आभ्यां परिभाषाभ्याम् एष विषयः सिद्धो भवति इति तत्र अस्माभिः श्रुतं, पठितं, विस्तरेण ज्ञातं। मित्वात् ह्रस्वः भवति, मितां ह्रस्वः इत्यनेन, अतः श्रपयति इति भवति, न तु शापयति इति। पाकादन्यर्थे तु तत्र शापयति इति अपि प्रयोगः भवति, स्वेदयति इति अर्थः। ततश्च ज्ञाधातुः मारणतोषणनिशामनेषु पठितः। निशामनं चाक्षुषज्ञानमिति माधवाचार्यः कथयति, ज्ञापनमात्रमिति अन्ये आचार्याः कथयन्ति। अत्र निशानेषु इति पाठान्तरमपि दृश्यते। निशानं नाम तीक्ष्णीकरणम्। येषु एव अर्थेषु अयं ज्ञा इति धातुः मित् भवति इति तत्र उक्तम्। अपरः धातुः ज्ञप इति मिच्च, सः मित् भवति, चुरादिषु पठ्यते। तत्र ज्ञापनं मारणादिकम् इति च तस्य अर्थः भवति, एवं खलु। तस्य चुरादौ पठितस्य ज्ञप इत्येतस्य ज्ञापनं मारणम् इति अर्थः भवति, एवं खलु इति भेदः दर्शितः। तत्र व्याख्याने लक्षणेषु अपि भेदः दृष्टः, नाम उदाहरणेषु अपि भेदं पुरस्कृत्य अत्र अस्माकं कृते बोधितं। ततः कथं विज्ञापना भर्तृषु सिद्धिमेति इति, अपि च तज्ज्ञापयत्याचार्यः इति च अन्यद् यद् उदाहरणं वर्तते, अनयोः उदाहरणयोः अयं भेदः कुतः, नाम अत्र कुतः ह्रस्वः न भवति इति चेत् तत्र उक्तं माधवमते अचाक्षुषज्ञाने मित्वाभावात् इति प्रतिपादितं। ततश्च ज्ञापनमात्रे मित्वमिति मते तु ज्ञानयोगे इति चौरादिकस्य
अपि धातोः अत्र ग्रहणं कर्तुं शक्यते, धातूनाम् अनेकार्थत्वात् इति तत्र उक्तम्। अपि च निशानेषु इति पठतां हरदत्तादीनां मते तु या कापि अनुपपत्तिः न जायते इति तत्र उक्तं। तदनन्तरं चलधातुः कम्पनार्थे अपि मित् भवति, तदर्थमत्र पाठः कृतः। तत्र उक्तं चलकम्पनेति ज्वलादिः, चलयति शाखां, कम्पनात् अन्यत्र तु शीलं चालयति इति तत्र उक्तम्। अन्यथा करोति इत्यर्थः इति तस्य अर्थः दृष्टः। हरतीत्यर्थः इति स्वामी, अर्थात् ततश्च सूत्रं चालयति अर्थात् क्षिपति इति अर्थः च तस्य तत्र दृष्टः। एतावत् पठित्वा तदनन्तरं तत्र छदिर् धातुः मूले दृश्यमानः वर्तते, परन्तु व्याख्यात्र तत्र उक्तं यत् अत्र इकानिर्देशः वर्तते। यदि इकानिर्देशः स्यात् तर्हि तु छदिः ऊर्जने इति स्यात् प्रायः। यतोहि इतः प्राक्तनस्य धातोः अपि तत्र इकानिर्देशः कृतः कम्पने चलिः इति, अतः अयमपि इका एव निर्देशः स्यात्। अतः पुस्तकेषु क्वचित् लेखनदोषः जातः स्यात् इति अत्र अनुमीयते मया। व्याख्यात्र तु स्पष्टतया उक्तं यत् इकानिर्देशः कृतः वर्तते इति। एतं धातुमादाय अस्माभिः इतोपि अग्रे पठनीयं वर्तते। पठन्तः च वयम् आस्म गतपाठे अग्रे अनुवर्तनीयं वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् अस्माभिः तत्र लक्षिताः। कम्पने चलिरिति इकानिर्देशोऽयं, चलधातुः कम्पने मिदित्यर्थः, ज्वलादिरिति तस्य चलेः कम्पने मित्वार्थोत्रानुवादिति भावः, शीलं चालयति इति अत्र कम्पनार्थकत्वाभावान् नमित्वमिति भावः, तदाह अन्यथा करोतीत्यर्थः, धातूनामनेकार्थत्वादिति भावः, छदिरूर्जने इति इकानिर्देशोऽयं। सम्यक् अयम् इकानिर्देशः कृतः वर्तते इति भावः। एवं खलु। ततः इतः अग्रे अस्माभिः पठनीयं वर्तते। एतावान् विषयः गते पाठे प्रवृत्तः। अयं 24शततमः पाठः, गतपाठः अस्माकं क्रमे प्रवृत्तः। अधुना तावत् 25शततमः पाठः अस्माकं क्रमे अग्रे अत्र आरब्धो भवति। तत्र व्याख्यातारं पुरस्कृत्य वयम् अग्रे प्रविशामः। तत्र कथयति, छदधातुरूर्जने मित् इत्यर्थः। अयं यः छद् इति धातुः वर्तते, सः धातुः ऊर्जनार्थे नाम ऊर्जने अर्थे मित् भवति। समीचीनम्। अग्रे कथयति, ऊर्जनं बलवत्करणं प्राणनं वा इति। बलवत्करणम् अपि च प्राणनम् ऊर्जबलप्राणनयोः इत्युक्तेः। ऊर्जधातुः अस्मिन् अर्थे उक्तः वर्तते, अतः ऊर्जनम् इत्यस्य अयम् अर्थः ग्राह्यः। स एव च अर्थः अत्र छदधातोः अपि वर्तते इति भावः। कथयति, अन्यत्र पठितस्य अत्रार्थविशेषे, अन्यत्र पठितस्य अत्र अर्थविशेषे णौ मित्वार्थः अनुवादः इति सिद्धान्तः। अर्थविशेषे सति ण्यन्ते नाम णिच प्रत्ययः यदा परतः भवति तर्हि मित्वं भवतु इत्येतदर्थमत्र अनुवादः नाम अत्र पठितः वर्तते अयं धातुः इति भावः। कथयति, छदधातुस्तु अयं चुराद्यन्तर्गणे युजादौ पठितः नाम चुरादिषु अपि अन्तर्गणः वर्तते युजादिगणः, तस्मिन् गणे अयं धातुः पठितः। कथयति, तस्य अत्र अनुवादः व्यर्थः। कुतः? नान्ये मितः अहेतौ इति
ज्ञपादिपञ्चकव्यतिरिक्तस्य चुरादौ मित्वनिषेधात् इत्यत आह छद अपवारणे इति मूले पश्यामः। छद अपवारणे इति चौरादिकस्य स्वार्थे निजभावे मित्वार्थोऽयम् अयम् अनुवादः। व्याख्याता कथयति चुराद्यन्तर्गणयुजादिपठितस्य आधृषाद्वा इति स्वार्थिकनिजभावे निजभावपक्षे निजः अभावपक्षे ऊर्जने अर्थे मित्वार्थः अनुवादः इत्यर्थः। नाम मित्वार्थः अयम् अनुवादः कृतः वर्तते। नाम चुरादिषु अन्यत्र क्वचित् पठितः धातुः तस्य अनुवादः नाम तस्य पुनः अत्र पठनं कृतं वर्तते इति भावः। कथयति हेतुमण्णिचि इत्यर्थः। अस्तु, अग्रे कथयति स्वार्थिकणिचि सत्येव नान्येमितः इति निषेधप्रवृत्तेरिति भावः इति। नाम नान्यमितो अहेतौ इति खलु उच्यते। अतः स्वार्थनिचि सत्येव तस्य प्रवृत्तिः भवति इति भावः। हेतुमण्णीचि सति तु तस्य प्रवृत्तिर्न भवति इति भावः। आम् इति मूले पठितायाः पङ्क्तेः अभिप्रायः। एवं खलु उक्तं खलु छद अपवारणे इति चौरादिकस्य स्वार्थे निजभावे मित्वार्थः अयम् अनुवादः। नाम चौरादिकस्य स्वार्थे निजभावे नाम स्वार्थे यः णिच् विधीयते तस्मिन् अभावे नाम हेतुमण्णिचि मित्वार्थः अयम् अनुवादः। नाम सोऽपि मित् भवतु, अतः ह्रस्वः भवतु, छदयति इति रूपं भवतु, तदर्थम् अयम् अनुवादः कृतः वर्तते इति भावः। नाम पुनः पाठः अत्र कृतः वर्तते इति भावः। सम्यक्। ततः अग्रे कथयति अनेकार्थत्वात् ऊर्जेः अर्थे वृत्तिः इति। व्याख्याता कथयति ननु अपवारणार्थकस्य छदेः नाम अपवारणार्थकः अयं छदधातुः खलु, तर्हि तस्य कथम् ऊर्जने वृत्तिः नाम ऊर्जनार्थे वृत्तिः कथं भवति इत्यतः अनेकार्थत्वात् नाम अनेकार्थत्वात् अयमर्थः अत्र स्वीक्रियते इति भावः। अनेकार्थत्वात् ऊर्जे अर्थे वृत्तिः नाम ऊर्जे अर्थे वर्तते अयं धातुः इति भावः। सम्यक्। अग्रे कथयति ननु व्याख्यातारं पश्यन्तु। ननु स्वार्थनिजभावे सति मित्वं किमर्थम् इत्यत आह छदन्तं प्रयुङ्क्ते छदयति इति। एवं खलु छदन्तं प्रयुङ्क्ते छदयति मानव नाम छदयति इति प्रयोगः अपेक्षितः। नाम स्वार्थ तत्र हेतुमण्णौ ह्रस्वः अपेक्षितः, छदयति इति प्रयोगः अपेक्षितः। अतः स्वार्थनिजभावे सत्यपि मित्वम् अत्र उच्यते इति भावः। सम्यक्। तदेव कथयति अत्र हेतुमण्णिचि ह्रस्वः नान्येमितः इति निषेधस्तु हेतुमण्णिचि नेति भावः। तत्र सः निषेधः न प्रवर्तते यद् चुरादिषु पठितेन गणसूत्रेण उच्यते। अतः प्रकृते मित्वार्थम् अयं धातुः अत्र पठितः वर्तते इति भावः। अन्यत्रेति। अस्तु, ततः पूर्वम् अर्थः उक्तः खलु मूले पश्यन्तु बलवन्तं प्राणवन्तं वा करोति इत्यर्थः। सम्यक्। अग्रे किमुक्तम् अन्यत्रेति मूले पश्यन्तु अन्यत्र छादयति नाम ऊर्जनात् अन्यत्र अपवारणे इत्यर्थः नाम अपवारणार्थे। समीचीनं। तत्र तु दीर्घ एव भवति, अतः छादयति इति रूपं तत्र भवति इति भावः। सम्यक्। समीचीनम्। अग्रे कथयति स्वार्थेणिचित्विति मूले न ततः पूर्वं कथयति अपवारयन्तं प्रयुङ्क्ते इत्यर्थः। नाम अपवारयन् यः वर्तते तं प्रयुङ्क्ते इति अर्थो भवति इति भावः। अग्रे उच्यते स्वार्थेणिचित्विति मूले पश्यन्तु स्वार्थेणिचित् छादयति। एवं खलु तत्र ह्रस्वः न प्रवर्तते। नान्येमितः
इति सूत्रं पूर्वं पठितं खलु। नान्ये मितो हेतौ अहेतौ न अन्ये मितः इति एवं खलु। अतः तेन निषेधः तत्र क्रियते। तदेव कथयन्नस्ति इति निषेधस्य तत्र प्रवृत्तेरिति भावः। तत्र निषेधः प्रवर्तते अतः कृत्वा एव ह्रस्वो न भवति इति भावः। सम्यक् व्याख्याता कथयति बली भवति प्राणी भवति अपवारयति वेत्यर्थः। छादयति इत्यस्य एते अर्थाः सम्भवन्ति भवन्ति इति भावः। सम्यक् अग्रे तत्र पठ्यते जिह्वोन्मथने लडिरिति। जिह्वोन्मथने लडिः कथयति इकानिर्देशोऽयं कथयति लडधातुर्जिह्वोन्मथने मित् इत्यर्थः। नाम जिह्वोन्मथनार्थे मुखे जिह्वायाः उन्मथनं कुर्मः खलु, तस्मिन् अर्थे अयं लड् धातुः। लडेति मूले पश्यन्तु। लडविलासे इति पठितस्य मित्वार्थः अनुवादः कथयति लडविलासे इति टवर्गान्तेषु भ्वादौ नाम भ्वादिगणे एव अयं धातुः भ्वादौ पठितस्य जिह्वोन्मथने अर्थे मित्वार्थः अनुवादः इत्यर्थः। तर्हि पश्यन्तु सूत्रकारेण स्वयं ज्ञाप्यते यत् धातूनाम् अनेकार्थाः भवन्ति, अनेकार्थत्वं भवति इति। मित्वार्थः अयम् अनुवादः इत्यर्थः। समीचीनम्। ततः मूले किमुक्तम् आदौ व्याख्याता एव किं कथयन्नस्ति पश्यामः। एवञ्च धातुभेदाभावात् सर्वथा एव मित्वकार्यं भवति। गणभेदात् धातुभेदे तदभावयोर्विकल्पः स्यात् इति भावः। सम्यक् लडयति जिह्वां मूले पश्यन्तु। आदौ उक्तम् उन्मथं क्षोभणं नाम उन्मथं क्षोभणमिति भवति एवं खलु। लडयति जिह्वाम् इति उक्तं खलु। लडयति मूले उन्मथं क्षोभणम् इत्युक्तं खलु। जिह्वाशब्देन षष्ठी तत्पुरुषः। जिह्वाशब्देन षष्ठी तत्पुरुषः क्व जिह्वोन्मथने इति न अर्थकथने षष्ठी तत्पुरुषः वर्तते। जिह्वायाः उन्मथनं जिह्वोन्मथनम् इति। अतः तस्मिन् अर्थे अत्र अयं लड् इति धातुः वर्तते इति भावः। समीचीनम्। ततः कथयति लडयति जिह्वामिति उदाहरति अग्रे मूले। व्याख्यात्रा तत्र इङ्गितं कृतमस्ति। लडयति जिह्वां तृतीया तत्पुरुषो वा नाम तत्र तृतीया तत्पुरुषः अपि भवितुम् अर्हति। क्व जिह्वया उन्मथनं जिह्वोन्मथनम् एवं खलु। लडयति जिह्वां जिह्वायाः उन्मथनं मुखे करोति इति भावः। लडयति जिह्वया लडयति इत्यपि शक्यते इति भावः। व्याख्याता कथयति लडयति जिह्वाम् इति कथयति रसान् ज्ञापयति इत्यर्थः एवं खलु। मुखे जिह्वाचालनेन रसान् ज्ञापयति खलु। कां रसनार्थः जिह्वा। गतिबुद्धिः इति द्विकर्मकोऽयं बुद्ध्यर्थकत्वात् द्विकर्मकः अयं धातुः इति खलु। अतः एव ज्ञापयति इत्युक्तवान् खलु। अग्रे कथयति लडयति जिह्वयेति एवं खलु। कथयति व्याख्याता कथयति देवदत्तो रसान् जानाति तज्जिह्वया ज्ञापयति इत्यर्थः इति कश्चन विशिष्टः अर्थः वर्तते। मूले किमुक्तम् अन्ये तु जिह्वाशब्देन तद्व्यापारो लक्ष्यते। तद्व्यापार इति व्याख्याता कथयति शब्दप्रयोगादिजिह्वाव्यापार इत्यर्थः इति अन्येषां मते। अत्र अर्थभेदः ईषदेव अर्थभेदः, महान् अर्थभेदः इति न, ईषदेव अर्थभेदः। समाहारद्वन्द्वोऽयं क्व जिह्वोन्मथने तथा चेत् सप्तमी कथं सप्तमी भवितुमर्हति। जिह्वा च उन्मथनं च एवं खलु।
तदेव कथयति व्याख्याता। जिह्वा च उन्मथनं च इति समाहारद्वन्द्वः जिह्वा व्यापारे उदाहरति, तत्र पृथक् पृथक् उदाहरति। लडयति शत्रुं, पश्यन्तु, लडयति शत्रुम् इति कथयति। गेहे शूर् इत्यादौ शब्दप्रयोगेण गर्हते इत्यर्थः। एवं खलु। नाम हे धूर्ता, त्वं तु गेहे शूरोऽसि। यदा रणाङ्गणं प्रति आगत्य युद्धं कर्तव्यं भवति तदा तव पौरुषं नष्टं भवति, नपुंसकायसे। अतः गेहे शूर् इत्यादि व्यापारेण इत्यादि शब्दप्रयोगेण गर्हते, नाम निन्दति। एवं खलु। यतोहि तत्र विविधाः समासाः स्वीकृताः समाहारद्वन्द्वे, तर्हि अर्थद्वयं तत्र उत्पन्नं भवति। जिह्वाव्यापारार्थः उन्मथनार्थश्च। अर्थात् अग्रे कथयति उन्मथनं लोडनं भवति, सम्यक् कथयति इति अभिप्रेत्योदाहरति। किं लडयति दधीति मूले उक्तं खलु। लडयति दधि, अन्यत्र लाडयति पुत्र, अस्तु अस्तु, लडयति नाम विलोडयति इत्यर्थः, नाम दधि विलोडयति इति। तर्हि कथं कियन्तः विशेषाः अत्र सन्ति पश्यन्तु। अन्यत्र इति, अन्यत्र लाडयति पुत्रं, कथयति जिह्वोन्मथनात् अन्यत्र इत्यर्थः। लाडयति पुत्रं क्रीडयति इत्यर्थः, नाम पुत्रं क्रीडयति इति। लाडयति पुत्रम् इत्युच्यते। सम्यक्। इति कश्चन विशेषः लडधातोः विषये अत्र उक्तः। अग्रे व्याख्याता कथयति ग्लेपनं दैन्यमिति। मूले पश्यन्तु, अग्रिमः धातुः वर्तते मदीहर्षग्लेपनयोः। ग्लेपनं दैन्यं, दीनस्य भावः दैन्यं, दीनीभवनम् इत्यर्थः व्याख्याता कथयति। समीचीनम्। दैवादिकस्य मित्वार्थः अयम् अनुवादः, नाम अयं दैवादिकः धातुः परन्तु मित् भवतु तदर्थम् अत्र अनुवादः कृतः वर्तते। मित्वात् ह्रस्वः भविष्यति, अतः मादयति इति रूपं न भवति, मदयति इति रूपं भवति। हर्षग्लेपनयोः अर्थयोः इति भावः। सम्यक्। व्याख्याता कथयति ननु लडादौ शपि मदति इत्यादि स्यात् इत्यतः दैवादिकस्य मदति इति न भवति, तदाह षण्विकरणस्य एवायं, तथा च षण्विकरणस्य एवायमिति भावः। नाम षण्विकरणः एव अयं धातुः वर्तते इत्यर्थः। मदयति, हर्षयति, ग्लेपयति वा इत्यर्थः, अयमर्थः भवति। अन्यत्र मादयति नाम हर्षग्लेपनार्थात् भिन्नार्थः अस्य धातोः यत्र भवति तत्र मादयति इत्येव रूपं भवति इति भावः। समीचीनं। ततः अग्रे कथयति ध्वनशब्द इति नैव, ततः पूर्वं मूलेपि किमपि उक्तं खलु, अन्यत्र मादयति चित्तविकारम् उत्पादयति इत्यर्थः। चित्ते विकारस्य उत्पत्तिं करोति, उत्पत्तिं कारयति, चित्त विकारम् उत्पादयति, मादयति इति तत्र अर्थः अवगन्तव्यः। समीचीनं। ततः ध्वनशब्दे इति अग्रिमः धातुः वर्तते। कथयति पूर्वं, व्याख्याता कथयति पूर्वम् अनुनासिकान्तेषु अणरणेत्यत्र ध्वनधातुर्मूर्धन्यान्तः पठितः। ध्वण एवं खलु। अयं तु दन्त्यान्त इति भेदः, नकारान्तः वर्तते इति भावः। ध्वनशब्दे कथयति भाव्ययं मित्वार्थम् अनूद्यते। भावी अयं ज्वलादौ ध्वनशब्दे इति पठिष्यमाणः एव अत्र अग्रे पठिष्यते।
तर्हि ज्वलादयः अग्रे पठनीयाः वर्तन्ते इति एतेन स्पष्टता जायते। ज्वलादौ ध्वनशब्दे इति पठिष्यमाणस्य एव अत्र ध्वन्यात्मके अनुच्चारणजन्ये शब्दने मित्वार्थम् अनुद्यते इत्यर्थः। धातुभेदे तु मित्वतदभावौ स्यातामिति भावः यदि धातुभेदः स्यात्। सम्यक्। अतः पठिष्यमाणस्य एव अत्र अयम् अनुवादः वर्तते। पठिष्यते, अग्रे पठिष्यते। ज्वलादिषु कथयति ध्वनयति घण्टाम् इति मूले उक्तं खलु, ध्वनयति घण्टाम्। घण्टा शब्दायमानां करोति इत्यर्थः। अतः अत्र ह्रस्वः भवति, दीर्घो न भवति इति भावः। सम्यक्। अग्रे उक्तम् अन्यत्रेति, अन्यत्र ध्वानयति कथयति अस्पष्टोच्चारणात्मके शब्दने इत्यर्थः। तत्र तु भिन्नार्थः वर्तते। सम्यक्। तदेव उक्तं मूले अस्पष्टाक्षरम् उच्चारयति इत्यर्थः, ध्वानयति इति भावः। कथयति अत्रेति, मूले उक्तम् अत्र भोजः, नाम भोजः कथयति घटादौ इत्यर्थः। किं पङ्क्तिः पठनीया मूले, अत्र भोजः दलिवसि स्खलिरणि ध्वनित्रपि क्षपयश्च इति पपाठ। राजा भोजः अत्र एतान् धातूनपि पठितवान्। तत्र ध्वनिरणी उदाहृतौ, नाम तत्रेति दलिवल्यादिषु इत्यर्थः, नाम पूर्वम् उदाहृतौ नाम घटादौ इति शेषः, नाम घटादौ एतौ उदाहृतौ। तत्र ध्वनिः अनुपदमेव उदाहृतः, ध्वनिधातुस्तु अधुनैव उदाहृतः, एवं खलु। रणिस्तु कणरणगतौ इत्यत्र इति बोध्यं। रणधातुः तु तत्र उदाहृतः। कथयति भोजमते प्राक् अनयोः पाठः न इति पौनरुक्त्यम् इति। तन्मते पूर्वं पाठः नास्ति, अतः पुनः अत्र उक्तं, भोजमतं पुरस्कृत्य उक्तम् इति भावः। सम्यक्। अग्रे कथयति दलविशरणे वलसंवरणे स्खलसञ्चलने त्रपूषलज्जायाम् इति गताः, नाम भ्वादौ पठिताः इत्यर्थः। व्याख्याता कथयति, नाम भ्वादौ एते पठिताः वर्तन्ते। इह मित्वार्थम् अनुद्यन्ते इति शेषः। अत्र तु मित्वार्थमेव तेषाम् अनुवादः क्रियते इति भावः। अग्रे कथयति व्याख्याता धात्वन्तरत्वे तु मित्वतदभावौ स्याताम् इति भावः। नाम पृथक्तया धातुः कल्प्यते यदि तर्हि एकत्र मित्वं स्यात्, अपरत्र तस्य अभावः स्यात्, परन्तु मित्वमेव अपेक्षितम्, अतः अत्र पाठः कृतः इति भावः। कथयति ननु क्षपेः, तर्हि मूले किमुक्तं, तेषाम् अणौ दलयति वलयति स्खलयति त्रपयति इत्यादीनि रूपाणि भवन्ति इति अध्याहार्यं, इति अवगन्तव्यम्। एवं खलु। अधुना मूले या अन्या पङ्क्तिः वर्तते, तस्यां पङ्क्तौ प्रवेष्टुम् अवतरणिकां कथयति। ननु क्षपेः अत्र पाठात् णो ह्रस्वे, अणौ इति वक्तव्यं खलु। अणौ परतः ह्रस्वे इति चिन्तयामि, अणो इति जातं वर्तते, अतः तत्र वयम् अणौ इति कुर्यामः। पुनः पठामः। ननु क्षपेः अत्र पाठात् मित्वे अणौ ह्रस्वे क्षपयति इति वक्ष्यति, नाम क्षपयति इति रूपम् अग्रे वक्ष्यति। अस्त्वेवं नाम एवम् अस्तु। तथापि क्षयी क्षये इति भ्वादौ पठिष्यमाणस्य णौ आत्वे पुकि क्षापयति इत्यपि स्यात् वा न वा। क्षयी धातोः क्षपीत्यनुवादासम्भवात् तत्राह क्षयी इति कथयति। क्षयी क्षये इति वक्ष्यमाणम्य कृतात्वस्य पुकानिर्देशः। वक्ष्यमाणम्य इति किं, वक्ष्यमाणस्य इति खलु स्यात्।
आं सः सकारः एव कश्चन लेखनाभावः इव तत्र अवलोक्यते। अतः तत्र भवतामपि यदि अस्ति तर्हि परिष्करणीयम्। अस्तु। किमुक्तवान् मूले? आम्, क्षयी इति वक्ष्यमाणस्य कृतात्वस्य पुकानिर्देशः क्षपयति इति। नाम अत्र मित्वार्थं तथा निर्देशः अत्र अवगन्तव्यः इति भावः। व्याख्याता कथयति णौ आत्वे पुगि मित्वात् हरस्वे सति क्षपि इति क्षयी इत्यस्य अनुवादसम्भवः इति भावः। तथा रीत्या अत्र अनुवादः क्रियते तस्य धातोः क्षपयति इत्येव रूपं यथा स्यात् तदर्थम्। क्षयी इति धातुमादाय अस्माभिः पूर्वमपि विमर्शः कश्चन कृतः खलु, अथवा ज्ञा इति धातुमादाय एव कृतो वा इति। छदिर नदी मदयति, तत्र श्रापाके तत्र क्षाश्रयी इत्यनयोः विषये कृतं। सत्यं सत्यं, क्षयी इत्येतस्मिन् विषये न कृतम्। अतः तस्यापि अत्र अनुवादः अस्ति इति प्रतिपाद्यमानम् अस्ति। यदि पृथक्तया तु पाठः मूले न दृश्यते, सङ्ख्यासहितः पाठः न दृश्यते। अस्तु, अग्रे स्वन अवतंसने व्याख्याता कथयति अवतंसनम् अलङ्कृतिः। अवतंसनं नाम अलङ्कृतिः इत्युच्यते। अग्रे कथयति पठिष्यमाणस्येति। तत्र मूले आदौ उक्तं किं? शब्दे इति पठिष्यमाणस्य अनुवादः। नाम स्वनशब्दार्थे पठिष्यते अग्रे धातुः, तस्य अत्र मित्वार्थमनुवादः इति भावः। कथयति घटादिगणनात् ऊर्ध्वं स्वनशब्दे इति पठिष्यमाणस्य स्वनेः अवतंसने अर्थे णौ मित्वार्थः अत्र अनुवादः इत्यर्थः। धात्वन्तरत्वे तु मित्वतदभावौ स्याताम् इति भावः। यदि पृथक्तया एव धातुः कल्पितः तर्हि तु मित्वमपि भविष्यति, तस्य अभावोऽपि भविष्यति। अत्र पृथक्तया चेत् मित्वं भविष्यति, तत्र पठितस्य चेत् मित्वाभावः भविष्यति। तथा नापेक्षितं, मित्वमेव अपेक्षितम्। अतः तस्य अनुवादः अत्र वर्तते इति भावः। स्वनयति, भूषयति इत्यर्थः। अन्यत्र स्वानयति, मूले उक्तं खलु अन्यत्र इति व्याख्याता कथयति खलु, मूले च उक्तम् अन्यत्र स्वानयति। कथयति अवतंसनात् अन्यत्र शब्दे अर्थे णौ मित्वा भावान् ह्रस्व इति भावः। घटादयो मितः गणसूत्रम् अस्ति। अधुना आगत्य पठति। मितसंज्ञकाः इत्यर्थः। व्याख्याता कथयति गणसूत्रम्। अग्रे कथयति ननु घटादिषु मकारानुबन्ध अदर्शनात् कथं मितस्ते स्युः इत्यत आह मितसंज्ञकाः इति। मूले उक्तं खलु मितसंज्ञकाः इत्यर्थः नाम मित्कार्यभाज इत्यर्थः। नाम अतिदेशः एकप्रकारेण अयम् अत्र अवगन्तव्यः इति भावः। मित्कार्यभाजः वर्तन्ते एते इति भावः। समीचीनम्। इदानीम् अत्र अग्रे पुनः गणसूत्रम् एकम् उच्यते। तत्र जनीजृषिति इति व्याख्यात्र इङ्गितं कृतं। मूले पश्यन्तु जनीजृषक्नसुरञ्जोमन्ताश्च इति एवं खलु। तत्र व्याख्याता कथयति गणसूत्रमिदं कथयति अग्रे जनी जृष क्नसु रञ्ज येषां द्वन्द्वात् प्रथमा बहुवचनं। सम्यक्। अम् अन्ते येषां ते अनन्ताः क्रमिगम्यादयः एते अघटादित्वे अपि मितः इत्यर्थः।
मानवः इति सूत्रस्य अर्थः वर्तते। अतः एव केचन गामयति इति कथयन्ति, तथा न गमयति इति कथनीयम्। अवगमयामः इति कथनीयं, न तु अवगामयामः इति। एवं खलु गणसूत्रमिदं वर्तते। अपि च अस्तु, व्याख्यातर अग्रे उच्यते एते अघटादित्वेपि मितः वर्तन्ते इति भावः। अस्तु, अग्रे कथयति जीर्यतेरिति, मूले उक्तं खलु जीर्यतेरिति। जीर्यते क्व आयातम्? अत्र मूले तु इत्थं वर्तते अग्रे दृश इति षित्वनिर्देशात् जीर्यतेर्गणः। अस्तु अस्तु अस्तु, सम्यक् अस्तु, मूले पठनीयः, मूले पङ्क्तिः पठनीया। किमुक्तं? दृश इति षित्वनिर्देशात् जीर्यतेर्ग्रहणम् इति। एवं खलु, षित्वनिर्देशात् अत्र जीर्यतेः ग्रहणं कर्तव्यं, नाम षण्विकरणस्य ग्रहणं कर्तव्यं। तद् व्याख्याता स्पष्टीकुर्वन् अस्ति। दृश वयोहानौ इति षण्विकरणस्य इत्यर्थः, नाम षण्विकरणस्य अत्र ग्रहणं कर्तव्यम् इति भावः। अग्रे कथयति दृणाते स्त्विति जृवयोहानौ इति श्नाविकरणस्य मूले उक्तं खलु दृणाते स्तुजारयति। ध्रुवयोहानौ इति श्नाविकरणस्य षित्वाभावेन अत्र नाम गणसूत्रे ग्रहणाभावान् नमित्वमिति इति भावः। मित्वम् अत्र न भवति इति भावः। उदाहरन्ति इति मूले द्रष्टव्यं। केचित् जनीजृण्सु इति पठित्वा जनीजृष्णसु इति पठित्वा षणसु निरसने इति दैवादिकम् उदाहरन्ति केचन जनाः। कथयति तन्मते जृणातेरपि मित्वमिति भावः। एवं खलु इति केचन तथा कथयन्ति। अग्रे पुनः अत्र अपि च एते धातवः यथा यथम् अग्रे आगमिष्यन्ति खलु, यथा यथा तत्र अस्माभिः एतेषाम् एषा व्यवस्था नाम गणसूत्रोक्तमित्वव्यवस्था अपि स्मर्तव्या भविष्यति। गमयति इत्यादिषु सम्यक्। अग्रे उच्यते ज्वलह्वल, मूले पश्यन्तु। ज्वलह्वलमलनमाम् अनुपसर्गाद्वा। तत्र के वर्तन्ते एते इति चेत् तत्र ज्वल ह्वल मल नम् पञ्च वर्तन्ते खलु। किमुक्तम्? अनुपसर्गाद्वा, नाम सोपसर्गाः यदा भवन्ति, सोपसर्गाः यदा न भवन्ति, अनुपसर्गाः यदा एते भवन्ति तदा विकल्पेन मित्वं भवति। अतः मित्वपक्षे ह्रस्वः तदभावपक्षे दीर्घः इति भावः। सम्यक् कथयति व्याख्याता ज्वलह्वल इत्यपि गणसूत्रम्, नाम इदमपि गणसूत्रमेव वर्तते। प्राप्तविभाषेयम् इति, नाम एषा प्राप्तविभाषा वर्तते। ज्वलह्वलमलाम् घटादित्वात् नमेहमान्तत्वाच्च मित्वस्य प्राप्तेरिति भावः। एवं खलु। किं कथयति? प्राप्तविभाषेयम् इति आदौ मूले किमुक्तं पश्यन्तु। प्राप्तविभाषा नाम एषा प्राप्तविभाषा वर्तते। कथं प्राप्तविभाषा? तदेव कथयति। ज्वलह्वलमलां घटादित्वात् नमेहमान्तत्वाच्च मित्वस्य प्राप्तेः इति भावः। एवं खलु। नाम प्राप्तः अत्र मित्वं प्राप्तं वर्तते, परन्तु विकल्प्यते इति भावः। एवं खलु। ततः पूर्वं किं ज्वलयति ज्वालयति इति। उपसृष्टे तु नित्यं मित्वं यदि उपसर्गः वर्तते, उपसृष्टे नाम उपसर्गे सति उपसर्गः कश्चन यदि अत्र वर्तते तदा तु नित्यतया अत्र मित्वं भवत्येव इति भावः। सोपसर्गे इत्यर्थः। उपसृष्टे इत्यस्य अर्थं कथयति व्याख्याता सोपसर्गे इति अर्थः। एवं खलु। अतः प्रज्वलयति इति भवति।
एवं चेत् तर्हि कथं प्रज्वालयति प्रयोगः इति चेत् तदेव कथयति कथं तर्हि इति मूले पश्यन्तु। कथं तर्हि प्रज्वालयति उन्नामयतीति एते प्रयोगाः कथं प्रज्वालयति इति कथम् उन्नामयति इति कथं वा न वा खलु कथयति अनुपसर्गादिति विशेषणे सति ज्वलेः नमेश्चरणं मित्वविकल्पाभावात् जनीजृषीति मित्वात् ह्रस्वो नित्यः स्यात् इत्याक्षेपः। अयम् आक्षेपः वर्तते पूर्वपक्षिणः समाधत्ते घयन्तादिति मूले पठनीयं किमुक्तं घयन्तात् तत्करोति तदा चष्टेति णम् एवं खलु कथयति व्याख्याता एतत् प्रतिपादयति तत्करोति तदा चष्टेति अग्रे वयं पठिष्यामः एकं सूत्रं तत्करोति तत् आचरति इत्येतस्मिन् अर्थे अणिच प्रत्ययः भवति कथयति अपि च कस्मात् घयन्तात् शब्दात् घयन्तः कः अत्र ज्वालः ज्वलशब्दात् घञ् प्रत्ययः क्रियते ज्वाला इति शब्दः साध्यते अतः ज्वालं करोति ज्वालम् आचरति इति किमपि एतादृशं व्युत्पत्तिं पुरस्कृत्य अत्र प्रयोगः सिद्धः भवति तद् व्याख्याता इतोपि कथयन्नस्ति क्रमशः पश्यामः तत्करोति इति णौ इत्यनन्तरं समाधेयमिति शेषः नाम तत्करोति इति णौ समाधेयम् अग्रे कथयति प्रज्वलनं प्रज्वालः उन्मननम् उन्नामः भावे घञ् उपधा वृद्धिः प्रज्वालं करोति इति उन्नामं करोति इति च अर्थे अनयोः द्वयोः अर्थयोः तत्करोति तदा चष्टे इति णिचि अग्रे पठिष्यते इदं सूत्रं गणसूत्रमेव इति णिचि णौ इष्ठवति इति इष्ठवत्वात् टिलोपे नाम का स्थितिः भवति ज्वाल इ उन्नाम इ इत्यत्र टिलोपः अर्थात् अकारलोपः उभयत्रापि भवति अतः प्रज्वाल क्षन्तव्य ज्वाल इति न प्रज्वालि उन्नामि इति धातुः सिद्धः भवति सनाद्यन्तधातुः सिद्धः भवति एवं खलु कथयति टिलोपे सति तस्य स्थानिवत्वात् एवं खलु स्थानिवद्भावः भवति मित्वप्रयुक्तह्रस्वाभावे नाम मित्वप्रयुक्तह्रस्वत्वस्य अभावे सति अणिचपरकत्वं न लभ्यते खलु अतः प्रज्वालि उन्नामि इति आभ्यां लट् इति पिशपि गुणे आयादेशे प्रज्वालयति उन्नामयति इति रूपे इति भावः एवं रीत्या अत्र रूपद्वयं सम्भवति इत्युच्यते एवं खलु ततः कथयति ननु सम्पूर्वात् क्रमेः णौ सङ्क्रामयति इति रूपमिष्यते एवं खलु सम् इति उपसर्गपूर्वात् क्रम् धातुः वर्तते तस्मात् णिच् प्रत्ययः परतः भवति यदि तर्हि सङ्क्रामयति इति रूपम् इष्यते तत्र अमन्तत्वेन मित्वात् ह्रस्वप्रसङ्गः अमन्तत्वं वर्तते खलु तत्र सूत्रे उक्तं खलु अधुनैव गणसूत्रं पठितं खलु किं जनीजृषक्नसुरञ्जोमन्ताश्च अमन्ताश्च इति एवं खलु न च क्रमणं क्राम इति घयन्तात् तत्करोति तदा चष्टे इति णौ उक्तरीत्या ह्रस्वाभावः इति समाधानं सम्भवति कुतः क्रमेर्घञ्ः नोदात्तोपदेशस्य इति वृद्धिप्रतिषेधे सति क्रम इत्येव भवति न तु क्राम इति कृत्वा उक्तसमाधानासम्भवात् इति अभिप्रेत्या क्षिपति कथमिति एतावन्तं सर्वमपि पूर्वपक्षं मनसि कृत्य अत्र आक्षेपम् उपस्थापयति इति भावः कथमिति कथं सङ्क्रामयति इति कथयति समाधत्ते मितामिति नाम समाधानं प्रस्तौति मितामिति मूले पश्यन्तु मितां ह्रस्वः इति सूत्रे वाचित्तविरागे इत्यतः वा इत्यनुवृत्य व्यवस्थितविभाषाश्रयणादिति वृत्तिकृत् इति वृत्तिकारः कथयति व्याख्यातारं पश्यन्तु मितां ह्रस्वति सूत्रे वा इत्यनुवृत्य मित्वाभावे सङ्क्रामयति इति रूपमिति अन्वयः एवं खलु कथयति ननु कदाचित् ह्रस्वो दुर्वारः इत्यतः आह ह्रस्वः अपि तर्हि स्यात् खलु पक्षे व्यवस्थितविभाषया व्यवस्थितविभाषाञ्च वयं जानीमः एवं खलु लक्ष्यानुरोधेन एषा विभाषा प्रवर्तते इति भावः
व्यवस्थितविभाषया कथयति। तथा च अत्र ह्रस्वाभावः एव आश्रीयते इति भावः। नाम प्रयोगं लक्ष्यीकृत्य ह्रस्वाभावः एव भवति, सङ्क्रामयति इत्येव रूपं भवति इति भावः। एवं खलु वृत्तिकृदिति। भाष्ये तु नैतद् इति भावः। भाष्ये तु एतन्न दृश्यते, वृत्तिकारेण इदं प्रतिपादितं वर्तते इति भावः। एतेनेति मूले पश्यामः। एतेन नाम केन, व्याख्याता एतेन इत्येतस्यैव व्याख्यानं करोति अग्रे। व्यवस्थितविभाषाश्रयणेन इत्यर्थः। नाम अस्य आश्रयणं स्वीकृत्य। एवं खलु। अग्रे कथयति रजो विश्रामयन् राज्ञां धुर्यान् विश्रामयेति धुर्यान् विश्रामय इति सः इत्यादि व्याख्यातम्। नाम एतादृशेषु प्रयोगेषु तत्र विश्रामयन् विश्रामय इत्यादि व्याख्यातं। नाम एतेषाम् अन्येषामपि प्रयोगाणां तत्र सिद्धिः कृता, तेऽपि प्रयोगाः अत्र साधिताः इति भावः। वा न वा? इति कश्चन विशेषः अत्र उच्यमानः वर्तते। सम्यक्। अग्रे पुनः गणसूत्रं वर्तते। कथयति ग्लास्ना वनुवमाञ्च इत्यपि गणसूत्रं प्रथमार्थे षष्ठी। एवं खलु। कथयति नाम तत्र अर्थः कः? नाम ग्लास्ना वनुवमां, नाम ग्लास्ना वन् अर्थात् वम् इति एतेषां धातूनामपि मित्वं। व्याख्याता कथयति अनुपसर्गादिति मितः इति च मितः इति वा इति च अनुवर्तते। फलितमाह अनुपसर्गादिति मूले सूत्रार्थः उक्तः, गणसूत्रार्थः उक्तः। अनुपसर्गात् येषां मित्वं वा स्यात्। नाम उपसर्गः यदि एतेभ्यः पूर्वं प्रयुक्तः न भवति तदा विकल्पेन मित्वं भवति, तर्हि रूपद्वयं लभ्यते। एवं खलु। आद्ययोरिति कथयति आद्ययोः अप्राप्ते इतरयोः प्राप्ते विभाषा। नाम उभयत्र विभाषा अस्ति एषापि। एवं खलु। तत्र व्याख्याता कथयति ग्लास्ना इत्यनयोः अघटत्वादित्वात् अप्राप्ते मित्वे इतरयोः वनुवमोः प्राप्ते मित्वे विभाषा इत्यर्थः। नाम विकल्पः उच्यते इति भावः। तत्र वनेः वनु च नोच्यते इति घटादौ पाठात् वमेः तु अमन्तत्वान्मित्वप्राप्तिरिति बोध्यम्। एवं खलु। इति अयं विशेषः एतद्गणसूत्रस्थः अग्रे उच्यते। न कम्यमि च माम् तत्र न कम्यमि च माम् इति शमोदर्शने इति च गणसूत्रं। गणसूत्रद्वयं वर्तते। एवं खलु। परन्तु धातुत्वेनापि दृश्यते मूले शमोदर्शने। तत्र मूले पश्यन्तु न कम्यमि च माम्। ततः अनन्तरं किमुक्तम्? अमन्तत्वात् प्राप्तं मित्वम् येषां न स्यात्। केषां? कमि अमि चम् अर्थात् कम् अम् चम् इति एते ये त्रयः धातवः वर्तन्ते एतेषाम् अमन्तत्वात् मित्वं प्राप्तं भवति। परन्तु अत्र निषेधः उच्यते। अतः कामयते आमयति चामयति इत्येवमेव अत्र रूपाणि भवन्ति इति भावः। शमोदर्शने इत्यपि मूले गणसूत्रत्वेनापि निर्देशः वर्तते, धातुत्वेनापि निर्देशः वर्तते। एवं खलु। तत्र व्याख्याता किं कथयति इति पश्यामः। दर्शनं चाक्षुषज्ञानं शम उपशमे इति दैवादिकः षण्विकरणः एवात्र गृह्यते, न तु शम आलोचने इति चौरादिकः नान्यमितो हेतु इति तस्य
मित्त्वनिषेधः तदाह शाम्यतिरिति मूले उक्तं खलु शाम्यतिर्दर्शने मिन्न स्यात् नाम मित् न भवति इति भावः निषेधः उच्यते अमन्तत्वात् प्राप्तिः आसीत् खलु पूर्वं पठितेन गणसूत्रेण निशामयति रूपम् एवं खलु पश्यति इत्यर्थः रूपं पश्यति इत्यर्थः इति अर्थो भवति एवं खलु अग्रे कथयति उपशमार्थकस्यापि अनेकार्थत्वात् दर्शने वृत्तिः इति उच्यते अन्यत्र इति मूले पश्यन्तु अन्यत्र तु तत्र दर्शनादन्यत्र इत्यर्थः अन्यत्र तु प्रणयिनो निशमय्य वधूः कथाः इति खलु निशमय्य इति प्रयोगः वर्तते तत्र ण्यन्ताद् ल्यबन्तः प्रयोगः व्याख्याता कथयति श्रावयित्वा इत्यर्थः कथयति शमेर्ण्यन्तात् क्तो ल्यपि कृते ल्यपि लघुपूर्वात् णेरयादेशः नाम णेः स्थाने आयादेशो भवति इति भावः अतः भिन्नार्थे तु मित्वात् ह्रस्वः भवत्येव इति भावः नाम शमोदर्शनेति गणसूत्रोक्तः निषेधः अत्र नैव प्रवर्तते इति एवं खलु ततः कथमिति कश्चन प्रयोगः पृष्टः वर्तते मूले कथं तर्हि निशामयात् तदुत्पत्तिं विस्तरात् गदगतो मम इति क्वचित् काव्ये प्रयोगः तत्र निशामय इति प्रयुक्तं वर्तते एवं खलु मानवः तत्र व्याख्याता कथयति कथमिति दर्शनार्थकस्यैव शमेर्मित्वनिषेधे सति शृणु इत्यर्थे मित्वात् ह्रस्वप्रसङ्गान् निशामयेति कथमित्याक्षेपः समाधत्ते नाम तस्य समाधानं कथयति किं शम आलोचन इति चौरादिकस्येति मूले अवलोक्यतां शम आलोचने इति चौरादिकस्य क्षन्तव्यः व्याख्याता कथयति निशामयति रूपमिति शेषः नाम अयं धातुः न चेत् भिन्नः धातुः अस्ति खलु चौरादिकः सः ग्राह्यः तेन तु निशामय इति रूपं सिद्ध्यत्येव क्लेशो नास्ति अग्रे कथयति नान्यमितो हेतुः इति तस्य मित्वनिषेधात् इति न ह्रस्व इति भावः अतः ह्रस्वो न भवति इति भावः एवं खलु अग्रे कथयति व्याख्याता ननु चौरादिकस्य शमेः आलोचनार्थकत्वात् कथं श्रवणे वृत्तिः इत्यतः नाम आलोचनार्थकः अयं धातुः तर्हि श्रवणार्थे कथं वा प्रयुज्यते भोः इत्यतः अतः कथयति किं धातूनामिति मूले उक्तं खलु धातूनामनेकार्थत्वात् श्रवणे वृत्तिः शाम्यतिवत् नाम ह्यन्विकरणस्य शमेः उपशमार्थकस्य च दर्शने वृत्तिः तद्विदित्यर्थः एवं खलु यमो परिवेषणे इति उक्तं खलु मूले यमः परिवेषणे इत्यपि गणसूत्रं व्याख्याता कथयति नाम इदमपि गणसूत्रं वर्तते इति एवं खलु तत्र न कम्यमि इत्यादि सूत्रात् न इत्यस्य अनुवर्तनं नाम इत्यादि गणसूत्रात् न इत्यस्य अनुवर्तनम् अत्र वर्तते इति भावः एवं खलु तर्हि तत्र यमो व्याख्याता किं कथयति पश्यन्तु यमो परिवेषणे इत्यपि गणसूत्रं भोजनपात्रे ओदनापूपादिभोज्यद्रव्याणां स्थापनं परिवेषणं भोजनपात्रं भवति खलु स्थालिका इत्यादि तत्र ओदनापूपादीनि यानि भोज्यद्रव्याणि भवन्ति तेषां द्रव्याणां स्थापनं परिवेषणं भवति तदाह भोजनतः अन्यत्र इति मूले पश्यन्तु यच्छतिर्भोजनतः अन्यत्र
मिन् न स्यात् नाम यं धातुः तत्र स्तिपानिर्देशः यदा क्रियते तदा यं स्थाने यच्छ इति आदेशः भवति पाघ्राद्मास्थाम्ना नाम यः कोऽपि षित् परतः भवति तदा यं स्थाने यच्छ इति आदेशो भवति पाघ्राद्मास्था इत्यादिना एवं खलु अतः कथयति यच्छतिर्भोजनतः अन्यत्र मित् न स्यात् नाम अन्यत्र मित् न भवति इति भावः नाम तत्र अपरिवेषणार्थे इत्युक्तं खलु यच्छतिर्भोजनतः अन्यत्र नाम भोजनार्थात् भिन्नार्थे मित् न भवति मित्तुं न तस्य भवति इति भावः व्याख्याता कथयति यम उपरमे इत्यस्य उपसर्गवशात् परिवेषणे ततः अन्यस्मिन् अर्थे वृत्तिः सम्भवति एवं खलु तत्र परिवेषणे वृत्तौ मित्त्वं न इत्यर्थः अपरिवेषणे इत्युक्तं खलु अतः आयामयति इति महोदय उक्तं खलु कथयति अत्र अपरिवेषणे वृत्तेर्नमित्वमिति भावः तदाह द्राघयति इत्यर्थः द्राघयति व्यापारयति वा इत्यर्थः नाम एतदर्थद्वयमत्र भवति इति भावः दीर्घीकरोति इत्यर्थः इति व्याख्यात्रा इतोपि सरलीकृत्य उच्यमानं वर्तते व्यापारयति नाम प्रवर्तयति इत्यर्थः एवं खलु यमयति ब्राह्मणान् इति कथयति परिवेषणे तु यमयति ब्राह्मणान् इति परिवेषणार्थकत्वान् मित्त्वमिति भावः तदा भोजयति नाम भोजयति इत्यर्थः तत्र तु यमयति ब्राह्मणान् इति नाम ब्राह्मणान् भोजयति इत्यर्थो भवति इति भावः तत्र तु मित्वात् ह्रस्वः भवत्येव इति भावः एवं खलु ततः भुञ्जते ब्राह्मणाः तान् परिवेषणेन प्रवर्तयति इत्यर्थः एवं खलु ततः अग्रे कथयति ननु पर्यवसितं नियमयन् इत्यत्र कश्चन प्रयोगः पर्यवसितं नियमयन् अपरिवेषणार्थकतया नाम परिवेषणार्थः तत्र नास्ति मित्वाभावात् कथं ह्रस्वः इत्यतः आह पर्यवसितम् इत्यादि मूले अवलोकनीयं मूले पठनीयं किमुक्तं पर्यवसितं नियमयन् इत्यादि तु नियमवत् शब्दात् तत्करोति इति णौ बोध्यं नाम पूर्वं कश्चन प्रकारः उक्तः खलु तत्करोति तदा चष्टे इति व्याख्याता कथयति नाम विस्तरेण अत्र अभिप्रायं कथयति समाधानस्य कथयति नियमनं नियमः इति कथयति खलु ततः यमः समुपनिविशु च इति भावे अप्रत्ययः कृदन्तेषु पठिष्यते अग्रे तस्मान् मतुपु एवं खलु अग्रे कथयति नियमवत् शब्दात् तत्करोतीति नाम तत्करोति तदा चष्टे इति खलु पूर्वं पठितं णिचि विनिमतोर्लुक् इति मतुपः लुकि नाम नियमवत् वत् इत्यस्य लुक् क्रियते नाम मतुपः लुक् क्रियते विन्मतोर्लुक् इति अग्रे पठिष्यते तद्धितेषु ण्यन्ता लटश्यतरि नाम नियमि इति धातुः ण्यन्तः सम्पद्यते खलु ततः लट् भवति लटः शत्रुप्रत्ययः क्रियते कथयति नियमयत् शब्द इति भावः नाम नियमय इति शब्दः सिद्धः भवति वा न वा नियमय इति शब्दः एवं रीत्या सिद्धः भवति शतरि सति नियमयत् इति शब्दः सिद्धः भवति शतरि तस्य च पुल्लिङ्गे नियमयन् इति प्रयोगः भवति इति भावः इति तु मूलस्य पङ्क्तेः बोधः कारितः इदानीम् अत्र कश्चन अन्योपि विशेषः एतत् सम्बद्धः एव उच्यमानः वर्तते तं विशेषम् अपि अत्र विचारयेम अग्रिमे पाठे वयं विचारयिष्यामः अद्यतनपाठः तावत् अत्रैव उपसंह्रियते अत्रैव मङ्गलं कुर्मः श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिः हरदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरां
पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च भुहादिप्रकरणस्यास्य अस्माकं क्रमे 25-तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।